श्रीमन्नम्र सुरासुरेन्द्र मुकुट प्रत्योत रत्न प्रभा भासत्पादनखेन्दव प्रवचना भूदिन्दवस्थायिना ये सर्वे चिन सिद्ध सूर्यनुहुतास् ते पाठका साधवा स्तुत्या योगी जनैश्च पंच गुरुवा कुर्वन्तु ते मंगलम् कुर्वन्तु मे मंगलम् सम्यगदर्शन बोधवृत्तममलम् रत्नत्रयं पावनम् मुक्ति श्रीनगराधिनाथजिनपद युक्तोपवर्ग प्रदा धर्मसुक्ति सुधा चैत्यमखिलम् चैत्यालयं श्रालयम् प्रोक्तं च त्रिविधं चतुर्विधमी कुर्वन्तु ते मंगलम् कुर्वन्तु मे मंगलम् कैलासे वृषभस्य निवृतिमहि वीरस्य पावापुरे चंपायां वसुपूज्य सज्जनपते सम्मेदशैलेर्हता शेषाणामपि चोर्जयन्त शिखरे नेमीश्वरस्यार्हतो निर्वाणावनय प्रसिद्ध विभवा कुर्वन्तु ते मंगलम् कुर्वन्तु मे मंगलम् ज्योतिर्व्यंतरभावनामर गृहे मेरौ कुलाद्रौ तथा जम्बूशाल्मलिचैत्यशाखिषु तथा वक्षाररूप्याद्रिषु इक्ष्वाकारगिरौ च कुण्डलनगे द्वीपे च नन्दीश्वरे शैलेये मनुजोत्तरे जिनगृहा कुर्वन्तु ते मंगलम् कुर्वन्तु मे मंगलम् यो गर्भावतरोत्सवो भगवता जन्माभिषेकोत्सवो यो जातः परिनिष्क्रमेण विभवो यज्ञेवलज्ञानभाग् यक्कैवल्यपुरप्रवेशमहिमा सम्भावितस्वर्गिभिः कल्याणानि च तानि पञ्च सततम् कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् इत्थं श्रीजिनमङ्गलाष्टकमिदम् सौभाग्यसम्पत्प्रदम् कल्याणेषु महोत्सवेषु सुधियस्तीर्थङ्करा
शृण्वन्ति पठन्ति तैश्च सुजनैः धर्मार्थकामान्विता लक्ष्मीराश्रयते व्यपायरहिता निर्वाणलक्ष्मीरपि कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् कुर्वन्तु सन् मङ्गलम् सर्वमङ्गल